ओम श्रीं ह्रीं ग्रौं गं गणपतये वरवरदा सर्वजनमे वशमानये स्वाहा। ओम ऐं क्लीं सौः ओम ऐं अं हां ग्रौं गुं खं भगवद्भक्तादिनी सरस्वती देवी नमः स्वाहा। ओम ऐं ओम ऐं ओम ओम श्रीं ह्रीं क्लीं ऐं ह्रीं सौं सौ ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय మత్వని చెప్తున్నాడు మత్వని చెప్పు ఓం ఐం క్లీం సౌః ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ऐं ओम ओम ह्रीं ह्रीं श्रीं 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 लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं ओम ओंकार नमो नमो रूपालक ओंकार ओंकार ओंकारात्मात्मनः ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ऐं ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं ब्रह्म ब्रह्मयो ब्रह्मज्ञानी ब्रह्मस्वरूपः बीजकमनादस्ताग्रनाथपालकः ओ ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीवा ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कपिनाथः प्रियः कामः कपिनाथ जगदगः कपिनाथ जगत्ता कपर्ता कपीश्वरः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कपिजमनदाता जगन्मूर्ति प्रप्रदः कालात्मा कालविजा कालकालस्तु कालभुक्तरीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कालज्ञानी कालकर्ता कालहान कलार्धे कलार्धविधिकर्ता कलार्धप्रभारीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कलाभे कलवाता जागेशत्रादागसामधे कमलापति प्रियः काकसुरगुणकुलपालकः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कुलभर्ता कुलत्रादाकुलचारभारायणः राज्यवाक्लादगणशीघ्रमृतामधे ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणभवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कृष्ण कृष्णस्ते कृष्ण कृष्णभगवान् कृष्णभक्ता कृष्णभक्ता कबीर प्रदमान ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कालराज कुबेरस्य कुबेरनपालकः कुबेरधनदाता जगकुशल्यानन्दयमुनः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कौशलेशप्रीकधूकपालिकम्पालकः पारञ्जकर्णानुमहाकर्णानुविग्रहः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कार्यकर्ता दाता जगविकार्यकृतामिगः कूर्मती कूर्मर्ता कूर्मशिवरवान् ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कुडकुडाक्वानकुञ्जकमलानः कुञ्जरः गर्भाङ्गीकनाथ गर्भजीवनः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कल्पा भवानी कल्पा कल्पत्रदा कल्पविबोधकः कल्पाकलहस्तस्य कल्पकम्पतिस्सदा ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कमलप्रदक्रमाकमणी कलापान् कमलासनस्वन्दस्य कमलासरभुजगः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं कमलासुरदेवीजा कमलासुरवर्धः कमलासुरप्रीकम्बोकमकमदुःखरीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं किञ्जलकुर्वी किञ्जलकाः विनाशकः जगन्नाथ श्रीगणनाथ प्रहारकः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं गणनाथ सुबुद्धस्य गणनाथ प्रबोधकः गणनाथ सुबुद्धस्य गणनाथ ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं करार प्रेमस्य करार जुमसदा खड्गहस्तः खड्गधरः खड्गरीज खड्गः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं गञ्जरणप्रियगञ्जः गञ्जत्रादकमूर्तवान् केचरदाता केचरात्मा करारजित्तो ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं गञ्जरणपतिपूजः गञ्जरणदेवजञ्जलः कजोदः कजोदनप्रियसदा ह्रीं स्वाहा ओम ऐं क्लीं सौः सौ क्लीं ऐं शं शरणवाय ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी
वासुदेवाय नमः ओम ह्रीं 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 गरुत्मान् गरुडोगुप्यो गरुत्मान् गरुवारकः गर्विष्ठो गरुहट्टाजा गरुगरुणास्कारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं सं सर्वः ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं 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 गर्वोगुण प्रियोगुणो गुणसवी गुणारूढः गणत्रादा गणरुद्र गुणसप्रियोगुणी ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं सं सर्वः ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं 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 गणेश गणपाता जगदरु भगवनप्रियः गंभीरोद गणाकारो गर्मा गर्मप्रधानिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं सं सर्वः ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं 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 गणरक्षो गणरोगणतोगणसेवितः कवीशरु तात्ता गच्छता गणाधवारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं सं सर्वः ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गन्धमादरहस्ता जागतमादरभुजगः गन्धमादरसेवी जागतमादररूपधृतरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं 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 गुरुप्रिय गुरुश्री योगनोत्रः गुरुगीता प्रो गीता गीता जागुरुर्गुरुरीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गुरुप्रिय गीतरदोगितज्ञोगितमानभे गायत्र्या जपगोष्ठोष्ठदिनोद्घोष्ठवाणीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ओम ह्रीं ओम ह्रीं ओम ह्रीं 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 गोपाल गोपतगुष्टो गोपीवलवस्त्रः गोपीजनप्रीमन्दोगन्दभूतिकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गोष्ठपुरीकृतवारा गोविन्दो गोपुन्दकः गोवर्धनद्रगुर्वो गोवर्धनप्रभूतिकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गन्धर्वान् निरन्ततः यदादरुक्तगतियोगविहेश्वराणीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गिरिजामुखिर्वाणी भट्टपति सदा गिरिगिरिप्रियगर्भोगर्भोगर्भास्करीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं नमस्तेग्रासोग्रासोग्रासदाता गृहेश्वरः गृहे गृहे सबोग्राहो ग्रहदोषनाशनः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं ग्रहारूढग्रहणो गोलोकयोगभेक्षचागवाक्षोमोक्षदायिकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गणोकयोगणे तथा गरुडजलभः येहोगे प्रदोगयोगितगानपादाय नमः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं घरो घरत्रणो घृतो घृताश्रयप्रदः गर्गप्रियो गर्गतो गौतमो गौतमप्रदः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गंगास्नाय गजानदो गया पिंड प्रदायिका गोदमे तीर्थशालिजा गोदमे तीर्थभुजगः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गणेन्द्रो गणदाता गणतो गणधारकः गणान् भोगर्भोगौरव भट्टवीरप्रदः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं घोरदुष्टो घोरणगो घोरगादिगिरेन्द्रः घोरराक्षसगादिजागुरुपितर्पहारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गर्मो गर्मप्रदस्यवा गर्मरूपी गणाग्रहः गणद्गणतो गणपावचप्रियो गुणाग्रहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं गोगो गणस्वर्णो गुणो गुणतमनालय यकारो युक्तो चन्द्रकुमोदमोदकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं चन्द्ररूपचन्द्रचन्द्रात्मा चन्द्रभुजगः चन्द्रप्रेमचन्द्रबिम्ब श्यामरप्रीचन्द्रहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं ओम ह्रीं ह्रीं
चन्द्रवक्रजगोराट्टाजिनेत्रजितृभुजः त्रिजलात्मा जगज्जमे चलत्मजरोत्महारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभा ऐं ह्रीं क्लीं शिवाय ॐ ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं क्लीं ह्रीं चला चित्रोवचनमानश्चाचलति चिदाच्युतः चिदानन्दयतचेत्राजित्रोज्ज्वालकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं क्लीं शिवाय ॐ ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं ह्रीं छत्रछत्रपतिश्रीचतुर्भुजतां चलचित्रा जनगादिजपाग्रहारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं ह्रीं चतुर्भुजत्महारे जय चलदुरसदा छायाकरज्योति चन्द्राजन्मविद्याग्रोमकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं ह्रीं चन्द्रारधिजन्मवाचनवार्णवाक्खः चन्द्रचन्द्रचरमैचमीरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं ह्रीं क्षमाकारः क्षमाबन्धः क्षमापति प्रभुजः जलघातिजघारिजग्राम विष्णुवालकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं यं ह्रीं जनो जनार्दनोचिताचितार्थसंग्रह यदमुच्चरादितो जनार्दनप्रयोजिहारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं येदो जगत्ताजाजिपादयप्रियः जितेन्द्रियो यदारधि जितेन्द्रप्रयोजिहिरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जगदानन्दाताजाजितानन्दकारकः जगत्पुञ्जोजिर्जीवो जगताम्पकारकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जगत्दाता जगद्धारी जगद्बीजो जगत्पदा जगत्पतिप्रियो जिष्णुरक्षकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जिष्णुमूर्तिभूषितः जिष्णुवर्यो जिष्णुतो जिष्णुलोकाभास्करिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं प्रियोजाय गोजयजाभ्यः विजय प्रयोजनार्दो जगतो जनजीवनहरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं ज्यानन्दो प्रणवो जिभुजः जड्जडता जड्जसता जड्जकर्ता जगत्प्रियहरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगन्मङ्गलतो जीवो जगत्पावनपावनः हरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जगत्प्राणो जनकीपुत्रः जानकी परिपूज्यच्च जनकी सेवकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जानकी स्वकारी च जनकी दुःखमजनः यजुर्वेदोज्जभक्ताजुप्पाणप्रियवतीरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जिष्णुर्जिष्णुर्तो जिष्णुदाता जिष्णुविनाशनः जिष्णुराक्षसघातकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जितीनां हिरण्यश्च जितीनां वृतायकः जुञ्जुरोर्जुञ्जुनमोजुञ्जुवात्रिजयतारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं जलीरस्नोतो विमोर्तोदः सकारस्तकारस्तप्रभुजहारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं तिरुवट्टभर्ताक्षभप्रिवृत्रः दकारवर्णनिलेडकारात्मासुधारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं डकारविरणदकारवृतस्कः समर्थोडङ्कोडक्री प्राणहारकारिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं डाकिरीवृतदाता जाडाकिरी विनाशनः नटीनवर्तनकृताजाडिपोडिपात्रेतरहरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं डक्काडक्कारुडक्कावचनकमो स्वाहा नामजोडन्तोडवर्णस्याणसे जोडप्रभूजः हरिं स्वाहा ॐ ऐं क्लीं सौः सौः क्लीं ऐं शं शरणुभवाय ऐं ह्रीं श्रीं शिवाय ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ॐ ह्रीं यं ह्रीं तन्त्री तन्त्रप्रियस्तर्वा तन्त्री तन्त्रवाकः
तंत्र पूज्य तंत्रणदा तंत्र विद्या विशारदारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं क्लीं क्लीं तंत्र मंत्र जी तंत्रधार तंत्रवाका तंत्रवेत्ता तंत्रहर्ता तंत्रयंत्रवडप्रधारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं क्लीं क्लीं तंत्रदाता च तंत्रवतंत्रदायिका तत्त्वदाता च तत्त्वज्ञा तत्त्वप्रकाशकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं क्लीं क्लीं तंत्राज तमकलाद्रवासः तमस्तमप्रियस्तावे श्रीस्तावे तत्त्वधीरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं तपस्वी तपज्ञाता तपदापकारः तपस्तमस्तावे तपदापहारकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दापासी तिरबो दे तपोन तिरबो प्रभो तीर्थ तीर्थ रदा तीर्थवासी तीर्थधारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं तीर्थगुरुः स्वामी तीर्थविरोधः तीर्थसेवी तीर्थवती तीर्थवर्तमानाय स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं त्रिदोषः त्रिनेत्रश्च त्रिनेत्रपरिपालकः त्रिनेत्रपरिधाश्च त्रिनेत्रपरिपूजितारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वभायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं त्रिविक्रम त्रिपादोत्पः स्वर्णे स्वर्णिस्मः तमोर्वेदमोदं सीदं सुसंकातः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सरवणभव ऐं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं तमोक्तां राधमोमरिदमोदः तमोक्तां राधमोषधि गुणप्रदः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दैसमूर्ति दैसमृतबालकः तरुणतर्कविद्याचात्रकसास्त्रविशारदारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं तिमिङ्गलतत्त्वभर्ता तत्त्वधर्ता च तत्त्वविद्वा तत्त्वदर्शी तत्त्वगामी तत्त्ववानः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं त्रिदिवं त्रिदिवश्च त्रिकालसम्मिश्रः स्थाणुस्थाणुप्रियस्थाणुः सर्वबीजवाचकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दयावरः दयामूर्तया दया दानपावाय हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं देवेशो देवतो देवो देवराजा वर्गः दिनो देवदत्ता दिनोद्धरणदिवि त्रिपुरीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दिव्यो दिव्यरूपो दिव्यासृता स्वाहा दीर्घमुच्चो दीर्घयशो दीर्घमुच्चो दीर्घसूत्रप दीर्घमुक्को हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दीर्घदर्शी दूरदर्शी दीर्घबाहुः दीर्घः दानवारी दरिद्रारी दैत्यारी दशून्यहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं नौस्त्री दण्डी दण्डधरो दण्ड्यो दण्डप्रदायकः दामोदरप्रियो दत्तात्रेयः पूजनतत्परः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं धर्मी धर्मतन्त्र दत्तर रोग विनाशः धर्मो धर्मादिगो धर्मे धर्मशास्त्रपारायण हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं धर्मात्मा धर्महेताजा धर्मदार्गः धर्मध्वजो धर्ममूर्ति धर्मराज छत्रासकः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं धाता जीवो धनो धर्तो धर्मोधरी धर्मदा त्रिणकृताजा धर्मवृद्धि फलपालकः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं धरणीधर प्रियो धर्मी धर्मार्गः दात्रे सवधाजा दात्रे सवधभूतकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं क्लीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं दात्रे सवधाजा दात्रे सवधभूतकारिं
दात्रात्माच धराणाधोधराणाथ प्रबोधः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं धर्मिष्ठोदरमकितस्य लवणो दवळप्रिया दवळाभवस्ता दीर्घो दीर्घोदरी ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं ध्वनिरूपोदरी प्रणो ध्वनि धर्म प्रबोधक धर्माद्योधि विरोधाद्रोधि विरोधकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नारायणो नरो नेतानदिसो नरवानरः नदी संक्रमणो नाट्यो नाट्यवेत्ता रणप्रियः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नारायणः भुवनन्दी नन्दी भृङ्गिगणाधवः नन्दिकेश्वरः महाचारन्दिकेश्वरमुखारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नरसिंहो नटी निर्वीण सारदः नकायुधो नलो नीलो नलिन प्रबोधकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नत्वारुराधारणोत्वारुराधनः नरनारायणश्चोनग्राम महेश्वरः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नक्तहुस्त्रायुधोनिराकारोनिन्द्रः निष्कलङ्को निर्वच्छो निर्मलो निर्मोहकः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं नगरग्रामपालस्थानरुद्राणकारुभः नागकन्याविध्वंसीनाकारि वीणाग्रहारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पीताम्बरपुनाथः पुलिकाष्ठभवनः पद्माक्षपद्मोग्रस्य पद्मासनप्रपूजकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पद्मालिपुत्रः पूजितपुत्रः पद्मवाणी पद्मवदः पुण्डरीकाष्ठभवनः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पवनात्मजा पवनात्मजवपः परः परत्रः पद्मः परमः परमात्मकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पीताम्बरप्रियप्रेमा प्रेमप्रेमपालकः प्रौढः प्रौढवरः प्रेतदोषः प्रेतनाशकः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं प्रपञ्चनामयः वञ्चवञ्चाक्षरवणप्रियः पन्नगारिः प्रतापिचा परमण प्रदोषारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं परामर्शनसमनामरसेनमनासकः रजवादकस्तमहापराधरपराणमुत्तरीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पराजतमहापराधरपरापरः पाताल पुराणस्य पुरातनबलवङ्गमारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पुराणपुरुषपुरुषः पुरुषार्थपुरुषः लवङ्गेश्वरासुमी पृथ्वी स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पुण्यशील पुण्यराज पुण्यात्मपुण्यपालकः पुण्यकीर्ति प्रणवोत्कारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणोभायं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं प्रवीणसर्वसन्नश्चावार्तशिवासः हिङ्गेशपिङ्गरोमा प्रणवपिङ्गलप्रणहारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं वरासर्ववर्ता विपुलाभिषिद्धः पुण्यस्वलोकभ्रादितः प्रथमं पुरुषकुमारी स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं पराधरश्च प्रत्यक्षः हरमेति पितामहः प्रहलादविन्दपुत्रः वरद्कर्णोत्तरहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं भूत्कारभूत्करः भूष्यभूतमन्त्रभरणः स्फुटिकाद्रवाचार्यन्ति प्रणोत्तरहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरवणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं वायुरूपी वायुरूतो वायुवात्मा वायुनाथः वरमो वरतिरो भागो वरत्रतात् वरकारिं स्वाहा
ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विश्वेषु स्वरानश्च विश्वात्मा विश्वबालकः विश्वधाता विश्वकर्ता विश्ववेता विश्वामधेयं स्व ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विमलोज्ञानफलानुदायकः विमलोत्पलमकृत्यालात्मविलासपुरुद्धरीं स्व ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विद्वान् गुरुश्चां विद्वान् सेवकः बीजदो वीरिदो बीजहरि बीजप्रदो विभुः ह्रीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विजयोपकर्ता विभुः विश्वंजो श्रमजो सर्ताग्राब्धमणिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं तुलाकारातनादिवसदिनोत्तमः ब्रह्मपुच्छो ब्रह्मपुरो वानरो वनरेश्वराणिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं बलिबन्धनं प्रतिस्वतिजा सुमतिसुधा विभोक्ता च वासुदेवो वीरवीरो सुन्दरहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं मनमालि वरदंसी वार्णो विष्णुवरे विष्णुप्रियो विष्णुसेवी वायुभद्रविदुहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विपद्मावायुं सच्चा वेदवेदाङ्गपारकः भरद्वान् भरद्वादो भरत्कायो भरत्यसाः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं भरोत्रासो भरत्वाहो भरमूर्धस्ते भरद्वान् भृजङ्गो भरत्काय भरत्करहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं भरोत्यतिप्रदुच्चो भरलोकप्रदः भरत्सेव्यो भरत्यज्ञो भरद्विजां शारदाहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं प्रहोल्लोकतो विद्याविचारविधिकृते विग्रहो विग्रहणो जातिनासी जातिदः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं विशिष्टोदाता जगन्नाथ विनायकः वराहो सदानंदो भगवान भोगजनहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं भाग्यतो विकृताजा भगवप्रवृत्तिप्रियः भव्यो भक्तोर्ध्वजी भवाङ्गिरि भैनासनः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं माधवोत्तराणो विरामो महामृहे आयावद मनस्विजा मायावद मोक्षहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं मीनाः गुप्तौदो नदिमहेश्वरः मायानक्षत्राक्षस्य मायानक्षत्रनमः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं मायाश्रेयस्त्रियो मायावतुंसुयः मरोऽयं परोऽयं योजमतिक्रमाणः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं यमुना तीर्वाचा यमुना तीर्थचारणः रामो रामप्रियो रम्यो राघवो रघुनन्दनः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं रामप्रभु सुरद्रोणसेवी रमावधिः रावणारि रावणदस्तुलोरुगुंहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं क्लीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं रक्षोघ्नोरमधुतस्य रामेश्वरो राक्षसान्तकः रामभक्तो रामरूपो राजराजो रणोत्साहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं क्लीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं लङ्कावधूतकलकावघातिलताप्रियः लक्ष्मीनाथप्रियो लक्ष्मीनारायणात्मपादकारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं बलवनाभ्यङ्गश्चारकेश्वरमञ्जनः ब्रह्मस्वरूपी ब्रह्मात्मा ब्रह्मज्ञो ब्रह्मपालकहरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं ब्रह्मवादिजीविक्षेत्रं विश्वबीजविश्वदृक्वा विश्वं ब्रह्मस्वमूर्ति स्वाहाकारो अधविश्वदृक्वरीं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं शरणो ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं स्वात्मां सेव्यो दृष्ट्वा स्वे
न सुप्तः सुप्तप्रसुप्तः सुप्तात्मा सुप्तधारिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सर्वणीं सुरस्यातिर्भत्संस्कृति सर्वाः शाकंबरी सिद्धिद्रः शरणप्रधारिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं शङ्करस्कन्दिशब्दः संसुरी शिवाच्युतः श्रीरामरूप श्रीवासः श्रीप्रभ श्रीकरसुचिहिरिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं श्रीसहः श्रीधः श्रीकृच्छा श्रीकान्तप्रियश्रीनिधे षोडशसहस्रसंयुक्तः षोडशात्मा ह्रीं ग्रहारिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं षडाङ्गस्तोत्रनिरतः षडाननप्रभूतिः षट्क्षेत्रविद्ता षट्बाहुः षट्स्वरूपः षडूर्पारिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं नशं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सनातनचतुर्भाचरप्रबोधः सत्यात्मा च नाथाजातचरणपरायण हरिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं नशं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सौम्य सौम्यप्रदः सौम्य सौम्य सुतिपालकः सुग्रीवाजनः संसारभैनाशनः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्वणभव ऐं ह्रीं श्रीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सूत्रात्मा सूत्रसंध्यश्च स्थूलसर्वदिपान् सुरभिस्साकृसितुः सत्यः सत्यपराक्रमः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सत्यगर्भास्यतुः सिद्धस्तु सत्यगोचरः सत्यवादी सुकर्माच सदा आनन्दैकीश्वर हरिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सिद्धिः सत्यः सुसिद्धश्च सङ्कल्पसिद्धिः सदासुतमतालचरणः सप्तार्षि गणवन्दितः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सप्ताब्दिलग्नविरः सुतिपूर्वण्डः सप्ताङ्गराजसुकृतः सप्तमातुरऋषिः हरिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं सप्तचतुर्निधे सप्त सप्तपाताल सुत्रियः शङ्करः सहस्रास्यः सहस्राट्ठ सहस्रपातरिं स्वा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं हनुमानचताराजारोहरणेश्वरः सुतराट्ठाधिजातुतराट्ठाधिदायकः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं महादिस्वाणत्वचानत्वाध्यात्मोदकः इन्द्र ईश्वरोत्तमस्य वामनत्वरुषितः हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं त्रिवर्ण त्रिपादोपेतो ऐश्वर्य औषधीप्रियः औषध अंशवां सेवा अकार सर्वकारण हरिं स्वाहा ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय ओम ह्रीं ह्रीं श्रीं श्रीं लक्ष्मी वासुदेवाय नमः ओम ह्रीं जं ह्रीं ओम ऐं क्लीं सौः सौः क्लीं ऐं शं सर्ववायं क्लीं क्लीं शिवाय लोकपञ्चमेषु ओम मनस्पतिर्भवेद्दिव्येतराग्निस्मदः अग्रे सर्वदेवानां धूपोऽयं पृथ्वीधा धूपमाघ्राम्यामि वनस्पतिर्भवेद्दिव्येतराग्निस्मदः अग्रे सर्वदेवानां धूपोऽयं पृथ्वीधा धूपमाघ्राम्यामि साक्षात् दर्शयामि रामप्रियाय हनुमते वासत्वयाय यथा निवेदितं तथा वदामि प्रतीत्या साक्षात् दर्शयामि धूपमाघ्राम्यामि वनस्पतिर्भवेद्दिव्येतराग्निस्मदः अग्रे सर्वदेवानां धूपोऽयं पृथ्वीधा धूपमाघ्राम्यामि साक्षात् दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि ओम भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
यो योज्योत्यादों भोर्भवस्वाहं तत्सोदरुडे निमर्को देवचंदील संस्कोपचक्र ओम भोर्भवस्वाहं तत्सोदरुडे निमर्को देवचंदिमहे यो योज्योत्यादो सत्य मत्मेवज्ञमे अमृतभस्वामृतवस्त्रणो से आवाहे सर्वाभ्यो देवताभ्यो नमः आवाहे सर्वाभ्यो दिव्यो नमः सहस्रार्थमृता तारकेलगंडा अमृतकथामृतादिरसफला तदामृतरूपं प्राणाय स्वाहं अपानाय स्वाहं उदानाय स्वाहं ज्ञानाय स्वाहा समाय स्वामृतावधानमसे स्वप्रक्षालमे पादोप्रक्षालमे सुधात्मनीं समर्पयामि नमस्करो नमस्कारं समर्पयामि पौरुषुद्ध्यार्थं ताम्बूलं समर्पयामि आनन्दकर्पूर नीराजनं समर्पयामि नीराजनं చూపించు రెండు వెళ్ళేసుకున్నా ఇలా తగ్గిపెట్టేది ఇస్తున్నదా ఇలా రా రిలీజ్ ओम गुरुत्वार्थ शास्त्रे कर्पूर सकले सदा निराजनमय निराजनं समर्पयामि निराजनानन्तरं सुखात्मनीं समर्पयामि ओम राजाधिराजाय प्रसह्य स्वाहिने नमः वजम्मे श्रवणाय कृमे समे कामान् सब कामानि भक्तिं गामहे सर्वणे श्रवणोतु नादो कुबेराजमे श्रवणाय महाराजाय नमः इति सुवर्णमन्त्रपुष्पं समर्पयामि प्रदक्षिण नमस्कारं समर्पयामि साष्टांग प्रदक्षिण नमस्कारं समर्पयामि क्षत्रमाचादेवी चामरेकं